ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಅಜ್ಞಾನತಿಮಿರಾಂಧಸ್ಯ ಜ್ಞಾನಾಂಜನಶಲಾಕಯ ಚಕ್ಷುರುನ್ಮೀಲಿತಂ ಯೇನ ತಸ್ಮೈ ಶ್ರೀ ಗುರವೇ ನಮಃ. ಶ್ರೀಮದ್ದೇಶಿಕಪಾದೇಭ್ಯಃ ಸಶಕ್ತಿಭ್ಯೋ ನಮೋ ನಮಃ. ಸದಾ ಶಿಷ್ಟಾತ್ಮಚಿದ್ವ್ಯಕ್ತಿಕಾರಣೇಭ್ಯೋ ನಮೋ ನಮಃ. ಅತ್ರ ಸಭಾಯಾಂ ವಿರಾಜಮಾನಾನ್ ವಿದುಷಃ ಮಹತಃ ಪುರತಃ ವಿರಾಜಮಾನಾನ್ ಅನ್ಯಾಂಶ್ಚ ವಿದುಷಃ ನತ್ವಾ ಅಸ್ಮಿನ್ ಸತ್ರೆ ಸಮಾಪನಸತ್ರೆ ಸಮಾಪನ ಪರ್ಯುಕ್ತಿಂ ಕರ್ತುಂ ಉದ್ಯುಕ್ತೋಸ್ಮಿ. ಇದಾನೀಂ ದಿನದ್ವಯಂ ಯಾವತ್ ಇಯಂ ಸಭಾ ಪ್ರಾಚಲತ್ ಇದಾನೀಂ ಪೂರ್ಣತಾಂ ಏಷ್ಯತಿ. ನ್ಯಾಷನಲ್ ಕಾನ್ಫರೆನ್ಸ್ ಆನ್ ಶೈವಾಗಮ ಇತಿ ನಾಮ್ನಾ ರಾಷ್ಟ್ರೀಯ ಸ್ತರೆ ಇದಂ ಸದಃ ಪ್ರವರ್ತಿತಂ. ಅಸ್ಯ ಸದಸಃ ಮುಖ್ಯಂ ಉದ್ದೇಶ್ಯಂ ಕಿಂ ಇತಿ ಚೇತ್ ಅಸ್ಮಾಕಂ ಜ್ಯೇಷ್ಠೈಃ ಡಾಕ್ಟರ್ ಅಭಿರಾಮಸುಂದರ ಮಹೋದಯೈಃ ಉಕ್ತಂ. ವಿಶಿಷ್ಯ ಛಾತ್ರಾಣಾಂ ಅಧ್ಯಯನರತಾಃ ಯೇ ಶೋಧಚ್ಛಾತ್ರಾಃ ಸಂತಿ ತೇಷಾಂ ಕೃತೆ ಏವಂ ಏಕಂ ಕಾರ್ಯಂ ವಿದ್ಯತೆ. ವರ್ಷತ್ರಯಾಭ್ಯಂತರೆ ಪತ್ರಪ್ರಸ್ತುತಿಃ ಕರ್ತವ್ಯಾ ಇತಿ. ತತ್ರಾಪಿ ನ್ಯಾಷನಲ್ ಸೆಮಿನಾರ್ ಮಧ್ಯೆ ಪತ್ರಂ ಪ್ರಸ್ತೋತವ್ಯಂ ಇತಿ ನಿಯಮಃ ಅಸ್ತಿ. ಛಾತ್ರಾಣಾಂ ಕೃತೆ ವಿಶಿಷ್ಯ ಶೈವಾಗಮವಿಷये ये छात्राः परामर्शं कुर्वन्ति तेषां कृते एकं स्थानं देयं पत्रप्रस्तुत्यर्थम्. अतः अस्माकं श्री श्री रविशंकर महाविद्यालयस्य शैव वेदशिवागम पाठशालायाः प्रांशुपालैः सुंदरमूर्ति शिवाचार्यवर्यैः तद्वत् डॉक्टर अभिरामसुंदर महोदयैः उभाभ्यां मिलित्वा कर्नाटक संस्कृत महाविद्यालयस्य साहाय्येन तस्य महाविद्यालयस्य निदेशेन परिपूर्ण साहाय्येन च एतादृश सभा राष्ट्रीयस्तरे आयोजिता विद्यते. अत्र प्रस्तुतिः यदि क्रियते तर्हि तत्र तस्य पत्रस्य एकं वैशिष्ट्यं वस्तुतः भविष्यति इति कृत्वा एतादृशसन्दर्भः कल्पितः. यद्यपि अत्र महान्तः विद्वांसः आगत्य भाषणं कृतवन्तः तथापि छात्राणां शोधच्छात्राणां कृते अत्यन्तं वरदायकम् इदं सदः इति छात्रैः मनसि विभाव्यं. सभा इत्युक्ते कापि सभा चलति किमपि सदः प्रचलति इति तादृशबुद्धिः न स्यात्. यतः एतादृशस्थानं सर्वेषां सदा नैव उपलभ्यते. तादृशस्थानं कल्पितवद्भ्यः अवकाशं कल्पितवद्भ्यः अधिकृतेभ्यः कर्नाटक संस्कृत विश्वविद्यालय अधिकारिभ्यः कुलपतिभ्यः तद्वत् एतत् पाठशालायाः अधिकारिभ्यः सर्वेभ्यः साधुवादाः मया निवेद्यन्ते. ते प्रशंसार्हाः इति प्रथमं प्रस्तौमि अहम्. तत्र कर्नाटक अस्माकं पाठशाला वेद शिवागम पाठशाला इति वयं जानीमः. अस्माकं पाठशालायाः कृते अपि अस्यां पाठशालायां शोधसमितिः इति काचन विद्यते. रिसर्च इन्स्टिट्यूट इति वयं वदामः. तच्च रिसर्च इन्स्टिट्यूट कर्नाटक संस्कृत विश्वविद्यालयेन साकं सम्बद्धम् अफ्लियेटेड् विद्यते. तादृशसौकर्यं तावत् कस्यापि कुत्रापि तादृशसौकर्यं नास्ति. वेदपाठशालायां विद्यमान अध्यापकानां कीदृश मैण्ड् सेटअप् अस्ति इत्युक्ते वयं सर्वेपि एकस्मिन् कोणे स्मः. अस्माकं इतरविद्यानां च मध्ये सम्बन्धः नास्ति इत्येव विचारः. परन्तु अस्माकं सुन्दरमूर्ति शिवाचार्य महोदयानां
तथा न अस्माकं महाविद्यालयः अस्माकं पाठशाला अपि महाविद्यालयस्तरे तद्वत् विश्वविद्यालयस्तरे उद्धर्तुं योग्या विद्यते इति तादृशचिन्तया सह वस्तुतः एतत् कार्यं तैः कृतं विद्यते। अतः ते अत्यन्तं प्रशंसार्हाः। यथा वा कालिदासः वदति सहायमेकं मधुमेव लब्ध्वा कुर्यां हरस्यापि पिनाकपाणेः धैर्यच्युतिं के मम धन्विनः अन्ये इति कालिदासः वदति। मन्मथः इन्द्रस्य सदसि इन्द्रं प्रति वदति, किञ्चित् सदः सभा प्रचलति, मन्मथः दूरे एव प्रतिदिनं तत्रैव दूरे उपविशति। मन्मथस्य कार्यं किम् इति वयं जानीमः, कामजननमेव तस्य कार्यम्। अतः स्वर्गे तावत् दूरे एव अस्तु इति दूरे एव सः उपविशन् अस्ति प्रतिदिनम्। एकस्मिन् दिने इन्द्रः मन्मथः कुत्र इति दूरात् मन्मथं दृष्टवान् तावदेव। झटिति मन्मथः समीपम् आगत्य शिवस्य धैर्यच्युतिः किं कर्तव्या वदतु। सहायमेकं मधुमेव लब्ध्वा, मधुमासः इति एकः वसन्तमासः, मधुमासं सहायकत्वेन लब्ध्वा शिवस्य हस्ते किं विद्यते, पिनाकम् इति धनुः विद्यते। तादृशशिवस्यापि धैर्यच्युतिं कर्तुम् अहं प्रभवामि। परन्तु कस्य साहाय्यम् अपेक्षते इत्युक्ते मधुमासस्य साहाय्यम् इति। तद्वत् अस्माकं सुन्दरमूर्तिशिवाचार्यवर्याणाम् अस्माकम् अभिरामसुन्दरमहोदयाः मधुसदृशाः। अतः तान् मधुवत् सहायकत्वेन लब्ध्वा बहुभ्यः वर्षेभ्यः किम् इत्युक्ते प्रथमं वेङ्कटेशविश्वविद्यालयेन साकं सम्बन्धः कल्पितः, तदनन्तरं कर्णाटकविश्वविद्यालयेन साकं सम्बन्धः कियत्पर्यन्तम् इत्युक्ते BA प्रति MA प्रति एव सम्बन्धः कल्पितः। परन्तु इदानीं PhD इति शोधकार्यार्थमपि सम्बन्धं कल्पितवान् इत्युक्ते पश्यन्तु, छात्राणां कृते अहं वदामि, ते प्राचार्याः सन्ति, प्रांशुपालाः सन्ति, प्रतिमासं वेतनम् आगमिष्यति। BA वा भवतु, MA वा भवतु, पाठशाला वा भवतु, सदा वेतनम् आगमिष्यत्येव। BA करणेन अधिकवेतनं, MA करणेन ततोप्यधिकवेतनं, शोधकार्येण ततोपि अधिकं वेतनम् इति नास्ति। अतः स्वकीयं कार्यं स्वेच्छया कर्तुं ते प्रभवन्ति। तथापि छात्राणां हिताय, वस्तुतः तत् कार्यम् अस्माकं कृते क्लेशाय भवति, अहं वदामि, छात्राणां हिताय। छात्राः अत्रैव शिवागमपठनवेलायामेव BA, MA, PhD इति तादृशस्तरानपि अतीत्य तत्र उन्नतिं गच्छेयुः इति तादृशबुद्ध्या ते कृतवन्तः। अतः सर्वेपि छात्राः तेषां कृते आजीवं धन्याः भवेयुः इति छात्रान् निवेदयामि। मम कः क्लेशः इत्युक्ते अत्र बेङ्गलूरुमध्ये ये छात्राः ते अत्रैव सर्वं समाप्य अस्माकं महाविद्यालयं प्रति केऽपि न आगच्छन्ति। एवञ्च छात्राणां न्यूनता प्रतिदिनं भवति इति मम क्लेशः। तथापि पुरस्कारार्हः प्रशंसार्हाः एते महोदयाः इति वदामि। तादृशकार्यस्य अङ्गत्वेन इदं सदः रचितं विद्यते। तत्र वादे वादे जायते तत्त्वबोधः इति दृष्ट्या विदुषामपि तत्त्वविचारः भवतु इति एकत्र विदुषां कृते एवं कल्पनं कृतम्। अन्यत्र शोधच्छात्राणां पत्राणि अपि प्रस्तुतानि इति विश्वविद्यालयस्य स्तरः यः विद्यते तादृशस्तरः परिपालितः इति अहं विश्वसिमि। किं कारणम् इत्युक्ते विश्वविद्यालयात् प्रतिनिधयः आगताः, तेषाम् अवबोधार्थम् अहं वदामि। अतः तादृशस्तरः अत्र परिकल्पितः परिरक्षितः इति तादृशविश्वासम् अहं प्रकटयामि। पश्यन्तु, अस्य सदसः आरम्भवेलायां तत्र प्रथमं तत्र किञ्चित् अधिवेशनम् इनागुरल् सेशन् इति एकं विद्यते। अत्र तावत् व्यालिडिक्टरी सेशन् इति। किमर्थम् एतत्? सभा इत्युक्ते साक्षात् सभा प्रचलतु, किमर्थम् इनागुरल् इति एकं व्यालिडिक्टरी इति एकं किमर्थम् इत्येतत् इत्युक्ते इयं शैली तावत् नूतना इत्युक्ते नूतना न। प्राचीनकाले इत्युक्ते 2000 वर्षेभ्यः प्रागपि अस्माकं सम्प्रदाये एवं परिपाटी विद्यते।
तत्र उपक्रम उपसंहारन्यायः इति वेदान्तेषु ते वदन्ति। उपक्रमः इत्युक्ते आरम्भः, उपसंहारः इत्युक्ते समाप्तिः। उभयोः साम्यं स्यात्। आरम्भवेलायां यद्विद्यते तत्सर्वं तावत् समाप्तिवेलायाम् अस्ति वा? पश्यन्तु अस्माकं भारतीयानां बुद्धिस्थितिः कथमासीत् इति। इत्युक्ते आरम्भवेलायां विषयः अन्यः भवेत्, परिसमाप्तिवेलायाम् अन्यत्र परिसमाप्तिः इति तथा नैव स्यात् इति कृत्वा एव उपक्रमः उपसंहारः इति उभयोः उपक्रम उपसंहारन्यायः इति तद् अवलम्ब्य उपनिषत्सु उपक्रमः कथं विद्यते, उपसंहारः कथं विद्यते, उभयोः समानविषयत्वं विद्यते वा, तर्हि अद्वैते एव तात्पर्यं, तर्हि द्वैते एव तात्पर्यम् इति तादृशनिश्चयार्थम् उपक्रम उपसंहारं विषयत्वेन स्वीकुर्वन्ति शास्त्रज्ञाः। तद्वदेव अत्र इनागुरल् सेशन् मध्ये इत्युक्ते किं किं विषयत्वेन स्वीकृत्य इदं सदः तावत् प्रवर्तनीयम् इति सङ्कल्पः। उपसंहारवेलायाम् इत्युक्ते अस्मिन् व्यालिडिक्टरी मध्ये तावत् तत्सर्वं समापितं वा, अस्माभिः सङ्कल्पमध्ये ये ये विषयाः स्वीकृताः ते सर्वेपि निर्वर्तिताः वा इति एकवारं चर्वणं कर्तुमेव इदं सदः विद्यते। एवमेव न्यायशास्त्रेपि तत्र अधीतन्यायाः ते आगताः। न्यायशास्त्रे पञ्चावयववाक्यम् इति ते वदेयुः। प्रतिज्ञा, हेतुः, उदाहरणं, नियमनम्, उपनयनम् इति ते वदेयुः। पर्वतो वह्निमान् धूमात् यथा महानसः, यो यो धूमः सः सः वह्निमान् तस्मात् तथा इति पञ्च अवयववाक्यानि इति ते वदेयुः। आरम्भे पश्यन्तु, पर्वतः वह्निमान् इति आरम्भः, अन्ते तावत् तस्मात् तथा इति उभयोः साम्यम्। एवञ्च आरम्भे यथा विद्यते तद्वत् अवसानेपि विद्यते इति दृढीकर्तुमेव एवं व्यवस्था विद्यते न्यायशास्त्रेपि। तद्वत् तदर्थमेव इदं सदः कल्पितम् इति सदसः मुख्यम् अहं वक्तुम् इच्छामि। अत्र अस्माकं वस्तुतः ह्यः अहं न आसम्, अद्यापि प्रातःकाले नासं। किं किं प्राचलत् इति अस्माकम् अभिरामसुन्दरमहोदयाः अवदन्, तत्सर्वम् अहं श्रुतवान्। पश्यन्तु, वयम् अत्र अनेकशास्त्रज्ञाः सर्वे अनेके आगताः सन्ति, परन्तु शैवागमः इत्युक्ते मन्दिराणि सन्ति, मन्दिराणि एव शैवागमाः इति सर्वे एवमेव चिन्तयन्ति। घण्टानादनं, पूजनम्, अर्चनम्, अर्घ्यप्रदानं, नैवेद्यदानं, धूपदीपादिदानम् इति एतदेव आगमः। एतेषां कृते ये विधयः सन्ति ते एव विधयः आगमविधयः इति सर्वे चिन्तयन्ति। तथा न, आगमः इत्युक्ते ततोप्यतिरिच्य बहवः विषयाः सन्ति इति विशिष्य तात्विकदार्शनिकविषयाः इति वयं वदामः। तात्विकविषयान् दार्शनिकविषयान् बहिः आनेतुमेव अयम् आरम्भः कृतः, अयम् उद्यमः कृतः इति अभिरामसुन्दरं महोदयैः उक्तं। श्री रविशङ्करमहोदयानामपि सङ्कल्पः स एव इत्युक्तम्। एवञ्च अस्य सदसः मुख्यम् उद्देश्यं तदेव इति निश्चितं। तत्सर्वं कृतं वा इति एकवारम् अस्माभिः द्रष्टव्यं। पश्यन्तु, इदानीं शैवागमेषु त्रिपदार्थविवरणविचारः इति डाक्टर् TS षण्मुखशिवाचार्यैः स्वीकृतं। तत्र अनेके शास्त्राणि सन्ति। सर्वेपि किं जानन्ति इत्युक्ते चत्वारः वेदाः इति वेदान् जानन्ति, इतिहासं जानन्ति, पुराणानि जानन्ति, भागवतं जानन्ति। तद्वत् अद्वैतशास्त्रं जानन्ति, विशिष्टाद्वैतं, द्वैतम् इति प्रसिद्धानि सन्ति, तानि एव जानन्ति। परन्तु शैवागमेषु अपि बहवः दार्शनिकविषयाः सन्ति इति केऽपि न जानयन्ति। तत्रापि तमिळ्नाडुप्रदेशे यदि पश्यामः, विशिष्य सिद्धान्तशैवागमः इति नाम्ना कश्चन शैवागमः अस्ति, केचन शिवागमाः सन्ति। तत्र तेषां विषये एव इयं प्रस्तुतिः, इदं सदः विद्यते इति अस्माभिः ज्ञेयं। तत्र शैवागमेषु तत्र त्रिपदार्थविवरणं, पदार्थत्रयम्, अद्वैते तावत् किमपि नास्ति इति वयं विवर्तवादः एव प्रधानः। ब्रह्मसत्यं, जगन्मिथ्या, जीवो ब्रह्मैव नापरः इति प्रसिद्धं वाक्यम् अद्वैते। परन्तु अद्वैतशास्त्रं प्रसिद्धं विद्यते, अस्तु नाम तस्य शास्त्रस्य वैशिष्ट्यं विद्यते। परन्तु यथा वा अभिरामसुन्दरमहोदयैः उक्तम्, अन्यत् किमपि शास्त्रं विद्यते वा न वा इत्येव न जानन्ति
अद्यतन जनाः इति क्लेशदायकः अयं विषयः। तत्र शैवागमेषु त्रयः पदार्थाः, पतिः इति प्रथमपदार्थः, पशुः इति द्वितीयः पदार्थः, पाशः इति तृतीयः पदार्थः। अयं क्रमः विद्यते। प्रथमं पतिः, तदनन्तरं पशुः, तदनन्तरमेव पाशः इति क्रमः विद्यते। अस्य क्रमस्य किं कारणम् इति अस्माकं ग्रन्थेषु विवृतं विद्यते। विशिष्य 14 शतके आसन् सर्वदर्शनसङ्ग्रहकाराः इति सायनमाधवाचार्याः। तैः शैवदर्शनम् इति एकं दर्शनं कृतं विद्यते। 14 दर्शनेषु शैवदर्शनमपि विद्यते। तत्र अघोरशिवाचार्यैः यद्यदुक्तं तत्त्वप्रकाशिका इति एकः ग्रन्थः, तस्य ग्रन्थस्य व्याख्यायाम् अघोरशिवाचार्यैः यद्यदुक्तं तत्सर्वं सायनमाधवैः सर्वदर्शनसङ्ग्रहे शैवदर्शनप्रकरणे सम्यक् सङ्गृहीतं विद्यते। तं विषयमाधारीकृत्य अस्माकं षण्मुखशिवाचार्यैः सम्यक् भाषितम् इति बहुभिः उक्तं। विशिष्य श्री यूनिवर्सिटी कुलपति महाभागया तस्य षण्मुखशिवाचार्यस्य भाषणं सम्यगासीत् इति तया प्रशंसितं विद्यते। अतः सिद्धान्तसम्बद्धः एव अयं विषयः प्रथमः। तदनन्तरं पञ्चसादाख्यविमर्शः इति सुब्रह्मण्यशिवाचार्यैः कृतम् इति। केचन विषयाः शैवागमेषु अप्रसिद्धाः सन्ति। 10 कार्याणि इति तावत् अप्रसिद्धं विद्यते। पञ्चसादाख्यविषयाः अप्रसिद्धाः सन्ति। किं कारणम् इत्युक्ते एते विषयाः कस्मिंश्चिदेव आगमे शैवागमे उपलभ्यन्ते। विशिष्य अयं विषयः वातुलशुद्धम् इति कस्मिंश्चित् आगमे, वातुलागमे च अयं विषयः प्रसिद्धः। शिवसादाख्यं, कर्तृसादाख्यं, कर्मसादाख्यं, मूर्तसादाख्यम्, अमूर्तसादाख्यं, कर्तृसादाख्यं, कर्मसादाख्यम् इति पञ्चसादाख्यानि इति अस्माकं प्रसिद्धं विद्यते। तत्र सम्पूर्णं विश्वं तावत् अस्माकं शैवागमरीत्या पञ्चधा विभक्तं विद्यते। तत्र कला इति तस्य नाम, निवृत्तिकला, प्रतिष्ठाकला, विद्याकला, शान्तिकला, शान्त्यतीतकला इति। एवञ्च पञ्चकलानां कृते पञ्चसादाख्यं, किञ्च पञ्चकृत्यानि सन्ति। सृष्टिः, स्थितिः, संहारः, तिरोभावः, अनुग्रहः इति। तत्तदनुरोधेन पञ्चसादाख्यानि इति तैः विवृतम्। अयमपि सिद्धान्तशैवागमविषयः। तदनन्तरं षडध्वनिरूपणमिति। षडध्वनिरूपणं तावत् सर्वेषु आगमेषु विद्यते। तच्च डॉक्टर एस् शिवेन उक्तम् इति श्रुतं। षडध्वानः इति सम्पूर्णं विश्वं तावत् तत्र पञ्चकलाः इति उक्तं किल। पञ्चसु अपि कलासु षडध्वानः सन्ति। तत्र वागर्थाविव सम्पृक्तौ इति प्रसिद्धः श्लोकः। तत्र वाक्प्रपञ्चः, अर्थप्रपञ्चः इति प्रपञ्चः द्विविधः। वाक्प्रपञ्चः एव पुनः त्रिधा अस्ति, अर्थप्रपञ्चः पुनः त्रिधा अस्ति। वाक्प्रपञ्चः तावत् मन्त्रः, पदं, वर्णाः इति त्रिधा वाक्प्रपञ्चः। अर्थप्रपञ्चः तावत् तत्र तत्त्वं तद्वद् भुवनानि कलाः इति अर्थप्रपञ्चः त्रिधा। मिलित्वा तावत् षडध्वानः, षड्मार्गाः सन्ति। परशिवं प्रति गमनार्थं शैवागमस्य अयं सिद्धान्तः। अयं जगत् सत्यभूतः एव, न तु तत्र परिणामः भवति, परन्तु विवर्तः नास्ति इति शैवागमानां सिद्धान्तः। एवञ्च यद्यपि अयम् एवम् अस्ति तथापि ईश्वरप्राप्तये अयं सर्वोऽपि प्रपञ्चः तावत् मार्गसदृशः विद्यते इति षडध्वानः इति षडध्वविवरणं तैः कृतं। तत्र मन्त्रपदवर्णभुवनतत्त्वकलाः इति षडध्वानः। सोऽपि विषयः सिद्धान्तशैवागमसम्बद्धः एव। तदनन्तरं 37 तत्त्वनिरूपणम् इति। तत्त्वमिति चेत् केषुचित् दर्शनेषु तत्त्वम् एकमेव तत्त्वं, ब्रह्म एव तत्त्वम् इति। अन्यत्र तावत् तत्त्वद्वयं, पुरुषः, प्रकृतिः इति। अन्यत्र इत्युक्ते 24 तत्त्वानि, तदनन्तरं पुरुषः इति 25तमं तत्त्वम् इति एवम् अस्ति। शैवागमेषु तावत् तथा न, 36 तत्त्वानि सन्ति। 36 तत्त्वम् इत्युक्ते एतानि तत्त्वानि तत्त्वाध्वा इति अस्माभिः उक्तं किल। तत्र तत्त्वाध्वनि एतेषाम् अन्तर्भावः। 36 तत्त्वानि अपि त्रेधा विभक्तानि। तत्र प्रथम
चतुर्विंशति तत्वानि तावत् सांख्यशास्त्रे इतरशास्त्रेषु च यथा प्रतिपादितानि चतुर्विंशति तत्वानि तानि तत्वानि प्रकृतितत्वानि इति उच्यन्ते। शैवागमेषु तेषां तत्वानां चतुर्विंशति तत्वानां अशुद्धतत्वानि अशुद्धाध्वा इति तेषां नाम। अन्यानि तत्वानि तावत् सप्ततत्वानि इतरशास्त्रेषु न अङ्गीकृतानि। तत्र मायातत्वं, तदनन्तरं तावत् कलातत्वं, रागतत्वं, विद्यातत्वं, नियतितत्वं, कालतत्वं, अन्ते पुरुषतत्वम् इति सप्ततत्वानि। एतानि सप्ततत्वानि सप्तसु तत्वेषु मायातत्वम् इति इयं माया। तत्र शब्दः समानः भवेत्, अर्थः भिन्नभिन्नः। तत्र वेदान्तशास्त्रे यदि वयं पश्यामः, माया इत्यस्य आचार्याः पाठनसमये एवं वदन्ति, या मा सा माया इति वदन्ति। यत् नास्ति तदेव माया इति। परन्तु शैवसिद्धान्ते माया इति सत्यं वस्तु। माया इति अस्माभिः यदुच्यते, इदानीं यदुक्तं सा माया अशुद्ध, तत्र मिश्रमाया इति प्रथमं तावत् प्रकृतिमाया प्रथमं मया उक्तम्। इयं माया तावत् अशुद्धमाया इति उच्यते। अशुद्धमाया एव कारणं। तदनन्तरं तावत् पञ्चकार्याणि कानि इत्युक्ते कलातत्वं, रागतत्वं, विद्यातत्वं, नेतितत्वं, कालतत्वम् इति पञ्चतत्वानि कार्यतत्वानि। सप्तमः पुरुषः कलादिपञ्चकञ्चुकसंयुक्तः प्रकृतिं भोक्तुमुद्यतः। अतः तत्र चतुर्विंशतितमं तत्वं किम् इत्युक्ते प्रकृतितत्वं। प्रकृतितत्वं तावत् पुरुषस्य भोगत्वेन अस्ति। प्रकृतितत्वादारभ्य चतुर्विंशतितत्वानि भोगतत्वानि। एवञ्च प्रकृतिं भोक्तुं पुरुषः तावत् प्रकृतिं भोक्तुं किं करोति? कञ्चुकं धृत्वा प्रकृतिं भुङ्क्ते। कञ्चुकम् इत्युक्ते किं कञ्चुकम्? एतत् पञ्चकमेव कञ्चुकं। कला इति एकं तत्वं, रागः एतत् किम् इत्युक्ते किञ्चित् वदामः, यतः वेदान्तिनः नैयायिकाः आगताः इति कृत्वा किञ्चित् वक्तुं मम उत्साहः जायते। किमर्थम् इत्युक्ते जीवः अस्ति। जीवस्य शैवागमे इतरशास्त्रेषु जीवस्य चैतन्यम् इति नाम। यदा तावत् सः प्रपञ्चे प्रयुक्तः तदानीमेव जीवः इति नाम। अन्यत्र तावत् आत्मा इत्येव नाम, अथवा ब्रह्मणा साकम् ऐक्यं विद्यते इत्यतः चैतन्यम् इति नाम उच्यते, चैतन्यम् इति। परन्तु अत्र सिद्धान्तशास्त्रे चैतन्यम् इत्यपि न, चैतन्यम् अस्ति, तत्र विशिष्टं नाम विद्यते, पशुः इति नाम विद्यते। किमर्थं पशुः इत्युक्ते तत्र गौः यथा वा रज्वा बद्धा विद्यते, तद्वत् अयम् आत्मा, अयं जीवः तावत् सदा बद्धः विद्यते। केन बद्धः? आणवम् इति नाम्ना एकेन पाशेन मलेन सदा आवृतः विद्यते इति कारणात् तत्कारणं द्योतयितुमेव पशुः इति शब्दः अत्र प्रयुज्यते। एवञ्च सर्वत्र यदि आवृतः, अत्र आत्मनः स्वरूपं किम् इत्युक्ते शिवस्य ये ये गुणाः सन्ति ते सर्वेपि गुणाः आत्मनः अपि सन्ति। आत्मनः सर्वेपि गुणाः सन्ति। शिवे ये ये तत्र यत् षड्गुण्यं दृष्टं, ये षड्गुणाः दृष्टाः ते सर्वेपि अनन्तकल्याणगुणपरिपूरितः इति वदामः किल, ते सर्वेपि अनन्तकल्याणगुणाः तत्र आत्मनि अपि सन्ति। अयं भेदः, सः विमुक्तः अस्ति, अयं तावत् आवृतः अस्ति। शक्तिः अस्ति, परन्तु शक्तिः न प्रकाशते। किमर्थं न प्रकाशते? शक्तेः मुख्यम् अङ्गं तावत् अङ्गद्वयम् अंशद्वयम् उच्यते। तत्र चैतन्यं दृक् क्रियारूपं। चैतन्यम् इत्युक्ते ज्ञानं, क्रिया। तत्र सर्वविषयकज्ञानं, सर्वविषयककर्तृकत्वम् इति एतदुभयमेव चैतन्यं दृक्क्रियारूपं। तदस्त्यात्मनि सर्वदा तत् अस्ति आत्मनि सर्वदा अस्ति, परन्तु आवृतः विद्यते। यदि आवृतः तर्हि ज्ञानमस्ति इति, ज्ञानं नास्ति, क्रिया अपि नास्ति। यदि ज्ञानमपि नास्ति, क्रिया अपि नास्ति, तर्हि कथं वा सः भोक्तुम् उद्यतेत? भोगः नैव भवति किल। अतः ईश्वरः किं करोति? तस्मिन् आवरणे किञ्चिदिव प्रकाशं जनयति। यथा वा तत्र मोदकं वदामः, पूर्णं विद्यते, पूर्णस्य परितः तत्र तण्डुलपिष्टनिर्मित आवरणं विद्यते। अन्तः किमस्ति इति यदि द्रष्टव्यं तर्हि किञ्चिदिव रन्ध्रं कर्तव्यं किल। तद्वत् ईश्वरः किं करोति? तस्मिन् आणवमले किञ्चिदिव अंशं तावत् प्रकाशयति। कलातत्त्वाय नमः, ज्ञानबिन्दवे नमः। एवञ्च
ज्ञानं तावत् बहिरागतं बहिरागतम् इत्युक्ते प्रकाशते इत्यर्थः एवञ्च बहिः ज्ञानं प्रकाशमानं विद्यते इति कारणात् सः भोगे तस्य पुरतः विद्यमानं वस्तु लड्डुकं वा इति ज्ञातुं प्रभवति अतः एतदेव अयमेव अंशः कलातत्त्वम् इति उच्यते तदनन्तरं तावत् विद्यातत्त्वम् इति एकम् उच्यते पुरतः किं विद्यते इति ज्ञानमस्य स्यात् अतः विद्यातत्त्वम् इति एकम् उच्यते रागतत्त्वं तावत् तत्र तस्य अभिरुचिः स्यात् कश्चन स्यात् पुरतः लड्डुकं स्यात् सः सदा पश्यन्नेव अस्ति एवञ्च भोगे रुचिः नास्ति यदि रुचिः नास्ति तर्हि सः तं लड्डुकं न खादेत् एवञ्च तदर्थं रुचिः उत्पादनीया तदर्थं रागतत्त्वम् इति एकं तत्त्वं किञ्च कस्मिन् काले अनेन तत् लड्डुकं भोक्तव्यम् इति कालः अपेक्षते अतः कालतत्त्वम् इति एकं तत्त्वं कथं वा भोक्तव्यं केन प्रकारेण भोक्तव्यम् इति तदर्थं नियतितत्त्वम् इति एवञ्च कलातत्त्वं विद्यातत्त्वं रागतत्त्वं नियतितत्त्वं तदनन्तरं न तत्त्वं विद्या कालतत्त्वम् इति एवञ्च पञ्चतत्त्वानि मायातत्त्वस्य कारणभूतानि एतानि तत्त्वानि एतत् सर्वं कञ्चुकत्वेन स्वीकृत्य सः भोक्तुम् उद्यतते इति सप्ततत्त्वानि वस्तुतः पुरुषस्य न तत्त्वत्वं तथापि इतरतत्त्वेषु अन्तर्भूतः इति कृत्वा यतः शैवागमेषु तत्त्वम् इति शब्दः जडपरतया प्रयुज्यते इतरत्र तावत् तत्त्वं नाम तस्य भावः तत्त्वम् इति वस्तुतत्त्वं वदामः तत्र तत्त्वम् इति जडपदार्थः इति वदामः पुरुष एवम् अन्यः नैयायिकः इति कृत्वा अहं वदामि तत्र आत्मा मनसा संयुज्यते मनः इन्द्रियेण इन्द्रियम् अर्थेन ततः प्रत्यक्षमिति वदामः किल अत्र एते किं वदन्ति तत्र बुद्धिः विद्यते बुद्धिः नाम कश्चन जडपदार्थः एव किल बुद्धिः इति जडपदार्थः जडतत्त्वम् अस्माभिः अङ्गीक्रियते प्रकृतितत्त्वात् अनन्तरं गुणतत्त्वं गुणतत्त्वात् अधः अहङ्कारतत्त्वम् अहङ्कारतत्त्वात् अधः बुद्धितत्त्वम् इति अङ्गीक्रियते साङ्ख्यैः सर्वत्र अङ्गीक्रियते परन्तु बुद्धिः तत्र पदार्थविषयकज्ञानं तावत् आत्मनि यदि स्यात् तत्र बुद्धेः आत्मनश्च मध्ये कश्चन सम्बन्धः स्यात् किल तदर्थम् एते विद्यातत्त्वम् इति एकं तत्त्वम् अङ्गीकुर्वन्ति सम्बन्धं कल्पनार्थम् एवञ्च बुद्धितत्त्वं बुद्धिः किं करोति पुरतः किम् अस्ति इति गृह्णाति तदनन्तरं बुद्ध्या यत् गृहीतं तद् वस्तु विषयकज्ञानं कुत्र स्यात् इत्युक्ते आत्मनि स्यात् अतः विद्यातत्त्वम् इति एकम् एवं रीत्या सप्ततत्त्वानि अङ्गीकुर्वन्ति सत्यं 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 तत्र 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 ज्ञानम् इति गुणत्वेन अङ्गीकृतं ज्ञानमिति गुणत्वेन अङ्गीकृतं तत्र ज्ञान आत्मनः तस्य च उभयोर्मध्ये समवायसम्बन्धः अत्र तावत् बुद्धिः इति एकं तत्त्वम् अङ्गीकृतम् इति कृत्वा जडतत्त्वम् अङ्गीकृतम् इति कृत्वा विद्यातत्त्वेन अतः तावत् सप्ततत्त्वानि अङ्गीकृतानि ततः ऊर्ध्वं तावत् पञ्चतत्त्वानि कथम् इत्युक्ते इतः अस्माकं शरीरादिकं विद्यते नियमाः सन्ति एवम् अस्ति परन्तु अस्मान् अतिरिच्य ईश्वरादयः सन्ति नटेश्वरः अस्ति दक्षिणामूर्तिः अस्ति विष्णुः अस्ति एते देवाः सन्ति एतेषामपि लोकाः भवेयुः किल ते लोकाः अनेन पार्थिवांशेन कल्पितः वा तत्र उपादानं किम् इति एकः प्रश्नः आगच्छति किल एवञ्च तत्र उपादानत्वेन शुद्धतत्त्वम् एकम् अङ्गीक्रियते शुद्धं तत्त्वं तत्र शुद्धमाया इति तस्याः नाम एवञ्च मायात्रयं तत्र शुद्धमाया अशुद्धमाया प्रकृतिमाया इति एवं रीत्या एतत् सर्वं तावत् 37 तत्त्वेषु अन्तर्भवति इति तत् किं नीलकण्ठमहोदयैः तस्मिन् विषये भाषणं कृतं सोऽपि विषयः शैवागमेषु मुख्यभूतः विषयः तदनन्तरं शैवागमेषु मोक्षविषयः तत् साधनं च इति अयं मुख्यभूतः विषयः तत्र मोक्षः कः तत्र शैवागमः इति सामान्यतया वयं वदामः तत्र शैवागमाः भिन्नभिन्नाः सन्ति तत्र अत्र विषयीभूतशैवागमाः तावत् 28 शैवागमाः सिद्धान्तशैवागमाः ततोप्यतिरिच्य कापालिका तत्र अतिमार्गः अत्र ज्ञानार्थम् अहं वदामि विद्यास्थानं तावत् 18 एतासां विद्यानां भिन्नवर्त्मनाम् आदिकर्ता कविः साक्षात् शूलपाणिरिति स्मृतिः इति अनेक विद्यास्थानानि सन्ति तथापि शैवागमज्ञानां दृष्ट्या एवं तारतम्यमस्ति इति 5 सोपानानि सन्ति
तत्र प्रथमं निवृत्तिकला, तत् पूर्वं तस्य उपरि तावत् प्रतिष्ठाकला, तदुपरि विद्याकला, तदुपरि शान्तिकला, तदुपरि शान्त्यतीतकला इति स्तरः अत्र निश्चितः। तत्र विद्यास्थानानि अपि पञ्चधा विभक्तानि सन्ति। वैदिकानि प्रथमं तावत् लौकिकविद्यास्थानानि, लौकिकविद्यास्थानेषु मीमांसाशास्त्रं तावत् योजितं। तत्र स्वर्गः इति कश्चन अस्ति, देशविशेषः अस्ति इति एवं रीत्या ये अङ्गीकुर्वन्ति तानि आर्हतं, जैनं, लोकायतं एतत् सर्वं तावत् लौकिकम् इति। तदनन्तरं तावत् मीमांसा तावत् वैदिकम् इति। तदनन्तरं तावत् आध्यात्मिकमिति, आध्यात्मिक विभागे तावत् अद्वैतादीनाम् अन्तर्भावः। तदनन्तरं तावत् अतिमार्गः इति, अतिमार्गः इति कापालिकशास्त्रं, कालामुखशास्त्रम् एतासां विद्यानां तावत् अतिमार्गे अन्तर्भावः। तदनन्तरं तावत् उपरि उच्चस्थाने मन्त्रं, मन्त्रशास्त्रं, तन्त्रं, तन्त्रशास्त्रं, मन्त्रतन्त्रम् इत्येवं रीत्या शैवागमानां 28 शैवागमानां निर्देशः अस्ति। तादृश शैवागमेषु मोक्षः कथम् अस्ति इत्युक्ते लयः तत्तुल्ययोग्यता। यतः इतरशैवागमेषु कापालिकादिषु सङ्क्रान्तिवादः, परिणामवादः, सङ्क्रान्तिः शिवस्य सकाशात् तत्र सर्वज्ञत्वादिगुणाः आत्मनि सङ्क्रमन्ते इति सङ्क्रान्तिवादः इत्येवं वादाः सन्ति। परन्तु शैवागमे लयः तत्तुल्ययोग्यता, सा योग्यता न तत्तुल्ययोग्यता, सा योग्यता अन्या, इयं योग्यता अन्या इत्येवं रीत्या शैवागमेषु मोक्षविचारः। तत् साधनं च, साधनं किम् इत्युक्ते तत्र दीक्षैव मोचयत्यूर्ध्वम् ऊर्ध्वं धाम नयत्यपि इति एकं वाक्यं। दीक्षया एव मोक्षः भवति। दीक्षा नाम का इत्युक्ते परमशिवस्य व्यापारविशेषः एव दीक्षा। अस्माभिः क्रियमाणा दीक्षा तावत् क्रियावती दीक्षा। तत्र एवं रीत्या दीक्षा एव मोक्षस्य कारणम् इति उक्तं। परन्तु सिद्धान्तप्रकाशिका इति एकः ग्रन्थः मया वक्तव्यत्वेन निश्चितः, परन्तु समयः नास्ति। तत्र किं दीक्षितानामेव मोक्षः, दीक्षैव ऊर्ध्वं धाम नयत्यपि इति श्लोकः। तत्र तस्मिन् योगेन मोक्षः भवति, सन्यासेन मोक्षः भवति, तत्र कर्मणा मोक्षः, कर्मत्यागेन मोक्षः भवति इति बहवः पक्षाः मोक्षार्थम् उक्ताः। परन्तु ते सर्वेपि क्रममोक्षाः, क्रममुक्तिः इति। परममुक्तिः तावत् दीक्षया एव भवति। सा च दीक्षा शिवशक्तिरूपा इति तद्विषये तावत् अस्माकं जगदीशशिवाचार्येण उक्तं साधुवादाः तेषां कृते। तदनन्तरं श्रीकण्ठभाष्ये मार्ताण्डसोमयाजि विरचित शैवागमपद्धतिः विरचिता इति। तदनन्तरं योगविषये तत्र एन् ओवर्व्यू अनलैसिस् आफ् योगी पर्स्पेक्टिव्स् इन् शैवागम इति शरच्चन्द्र, तदपि योगपादः इति शैवागमेषु पादचतुष्टयं विद्यते। ज्ञानपादः, क्रियापादः, योगपादः, चर्यापादः इति। ते तद् योगपादविषये प्रतिपादितं। श्रीकण्ठभाष्ये देवताधिकरणं अभिरामसुन्दरमहोदयैः उक्तं। तथापि किं कारणम् अस्माकं शैवाः किमर्थं श्रीकण्ठभाष्यं न पठन्ति इत्युक्त्वा इति चेत् तत्र प्रतिपादितः विषयः अद्वैतं, शिवाद्वैतं, विशिष्टाद्वैतं, शक्तिविशिष्टाद्वैतं प्रतिपादितं। परन्तु सिद्धान्तशैवागमे तावत् द्वैतशैवम् एतत्। पूज्यपूजकभावेन द्विधा स्थितः शिवः। तत्र उभावपि शिवावेव, परन्तु सः पूज्यशिवः, अयं तावत् सदा पूजकशिवः एव। तादृशभेदः सदा अस्ति इति कृत्वा एव श्रीकण्ठभाष्ये तावत् न श्रद्धन्ते अस्माकं छात्राः। अनन्तरं मलपरिपाकविषये तारतम्यविचारः मुख्यः विषयः। मलशब्दस्य आणवमलम्, आणवं नाम अयं जीवः व्यापकः एव, तथापि कस्यचित् पदार्थस्य सम्बन्धेन अयम् अणुः सम्पद्यते। एवञ्च यस्य पदार्थस्य सम्बन्धेन सः अणुः सम्पद्यते तस्य अणोः अयम् इदम् आणवम्, अणुसम्बद्धपदार्थस्य आणवम् इति नाम। एवञ्च तस्य आणवमेव मलमिति उच्यते। तस्य परिपाकचतुर्धा परिपाकः प्रतिपादितः। सः सर्वेश्वर अय्यर् पद्मनाभन् महोदयेन प्रतिपादितः। परन्तु अस्य सर्वस्यापि मूलभूतविषयः कः इत्युक्ते तालपत्राणां संरक्षणं यदि न क्रियते तर्हि एतेषां विषयाणां प्राप्तिरेव अस्माकं न भवति इति कृत्वा अन्तिमविषयत्वेन वस्तुत्वेन तालपत्रपरिरक्षणरूपकार्यक्रमः, प्रस्तुतिरूपः कार्यक्रमः प्रस्तुतः इति। एते सर्वेपि विषयाः अस्माकं डाक्टर् अभिरामसुन्दरमहोदयैः एव एते विषयाः
चिताः इति कृत्वा तेषां कृतेपि पुनः एतादृशरूपेण अवकाशं कल्पितवद्भ्यः पुनः अहं मम धन्यवादान् नमस्कारांश्च निवेदयामि। तत्र समाप्तिः वक्तव्या, समाप्तिः पूर्णा इयं सभा इति तदर्थं किञ्चित् पद्यमहं वाचयामि। श्रीरविशङ्करपोषितसत्ता शैवसभेयमुपैति सदन्तं विद्वद्विभावलिमण्डितसत्र छात्रहिताय सदा स्मरणे स्यात्। इयं सभा कथं स्यात् इत्युक्ते इयं सभा श्रीरविशङ्करपोषितसत्ता तत्र गुरुरविशङ्करपोषितसत्ता श्रीरविशङ्करपोषितसत्ता श्री गुरु रविशङ्करमहोदयैः एव पोषिता विद्यते। अस्याः सभायाः पोषणं कृतं विद्यते। श्रीरविशङ्करपोषितसत्ता शैवसभा इयम् उपैति सदन्तं पूर्णतां याति इदानीं मया वक्तव्यमिति, अत एव प्रेसिडेन्शियल् स्पीच् इति उक्तम्, अत एव वदामि अहं। शैवसभा इयम् उपैति सदन्तं कथमासीत् इयं विद्वद्विभावलिमण्डितसत्रा। एकैकस्मिन्नपि सत्रे सर्वेपि विद्वांसः गजतुल्याः इभ आवळि, इभः इत्युक्ते गजः, आवळिः इत्युक्ते समूहः, तत्र गजसमूहः आगतः अत्र। विद्वद्विभावलिमण्डितसत्रा इयं सभा छात्रहिताय सदा स्मरणे स्यात्। एवं काचन सभा आसीत् इति अस्माकं सर्वेषामपि स्मृतौ स्यात् इति अहम् ईश्वरं प्रार्थये। अन्यः न केवलं रविशङ्करमहोदयैः आदृता अपि तु कर्णाटकसंस्कृतविश्वविद्यालयेनापि आदृता इयं सभा इति कृत्वा कर्णविभूषणविश्वकलादिप्रत्नसमाश्रय कल्पितसत्रं कर्णाटका संस्कृत यूनिवर्सिटी विश्वविद्यालयः इति वक्तव्यं। तदर्थं तत्र बहूनि पदानि मया प्रयुक्तानि। कर्णविभूषण कर्णाटकम् इति कर्णविभूषण विश्वकलादिप्रत्नसमाश्रयः, विश्वकलादिप्रत्नसमाश्रयः इत्युक्ते विश्वविद्यालयः। कर्णविभूषण विश्वकलादिप्रत्नसमाश्रय कल्पितसत्रं राष्ट्रियसत्सदः नेशनल् कान्फरेन्स् नेशनल् सेमिनार् इति अस्माभिः तस्य स्तरः विद्यते। तत्र सामान्य सभा इत्युक्ते तस्य कृते अन्य अङ्कः, तत्र नेशनल् इत्युक्ते अन्यत् विद्यते, तादृशवैशिष्ट्यं विद्यते। राष्ट्रियसत्सद आगमवस्तु प्रस्तुवत् इदं सदः आगमवस्तु प्रस्तौति, आगमवस्तु प्रस्तुवत् आत्मकृतार्थमियात् सत्, आत्मकृतार्थं सत् इयात्, एवञ्च कृतार्थतां यातु इति वदामि। तत्र कालिदासः वदति श्रेयः फलेन हि पुनर्नवतां विधत्ते। तत्र एतादृशसदसः आयोजनार्थम् अस्माभिः बहवः प्रयत्नाः क्रियन्ते, बहवः उद्यमाः। तत्र सुन्दरमूर्तिमहोदयाः जानन्ति कुत्र कुत्र विघ्नाः आसन्। यदि किञ्चित् अहं वदेयं तत्र पुरस्ताद् विद्यमानः सः अन्यथा वदेत्, सः एतद् असाधु इति वदेत्। तत्सर्वम् अतिक्रम्य कस्यचित् कर्मणः समापनम् इत्युक्ते भगीरथकार्यमेव। तादृशं कार्यं तैः रचितं। तत्र सर्वेषां छात्राणां, सर्वेषां पाठशाला अध्यापकादीनां, तद्वत् अस्माकम् अभिरामसुन्दरमहोदय षण्मुखप्रभृतीनां विदुषां सहयोगेन, तद्वत् कर्णाटकसंस्कृतमहाविद्यालयात् आगत विदुषां सहयोगेन च सम्यक् साधितम् इति तया तत्र श्री यूनिवर्सिटी कुलपति महाभागया अपि प्रतिपादितं। पुनः अपि एवम् एकं सदः भवतु। तत्र वयं प्रसववैराग्यम् इति वदामः। तत्र प्रसवकाले तावत् प्रसवे यत् दुःखम् अनुभवति सा नारी, तदानीं तस्याः चिन्तनम् एवं भवेत्, इतः परं तावत् तत्र पुत्रोत्पत्तये मया प्रयत्नः न कर्तव्यः, वस्तुतः नैव करवाणि इत्येव सा वदेत्। परन्तु अन्ते प्रसवानन्तरं पुत्रपुत्र्यादीनां मुखं दृष्ट्वा तावत् पुनः अपि एवम् उद्योगं करोमि वा इति तादृश उत्साहः भवेत्। तदेव प्रसववैराग्यम् इति वयं वदामः। कालिदासः वदति श्रेयः फलेन हि पुनर्नवतां विधत्ते। यदा फलेन साकं क्लेशः फलेन हि, यदा क्लेशः तावत् फलेन युक्तः भवति तदानीं पुनः नवतां विधत्ते। पुनः अपि प्रतिदिनं प्रतिमासम् एतादृशं सदः तावत्
वयं प्रवर्तयेयं वा इति उत्साहः भवेत्। तादृश उत्साहः सर्वेषाम् अपि भवतु, विशिष्य अस्माकं सुन्दरमूर्ति प्राचार्याणां कृते अवश्यं भवतु। तदर्थम् ईश्वरस्य कृपा सदा भवतु इति ईश्वरं प्रार्थ्य बहु समयः गृहीतः इति क्षमां प्रार्थ्य विरमामि। नमांसि। So I am so sorry. With the permission of chair, I would like to give two rejoinders to our honorable speaker. One is, as he said correctly, Shrikanta Bhashya deals with Advaita type of philosophy. But the problem here is, when we are not exposing such commentaries to the world, after some time you can't even find even the manuscripts. Let us teach the nuances of it and explain what is the main difference between the Shrikanta Bhashya and what we are practicing today. As he is rightly pointed out, Pujya Shivaha, Pujaka Shivaha. That has to be given. Otherwise, what will happen? There is no such commentary. This kind of information may go. In fact, in spite of all such agamas, 28 Moolagamas, 207 Upagamas, more than 18 Baddhatis, in spite of all these things, the most learned professor by name Dr. S.N. Dasgupta, he said that there is no philosophy in Agama. So such things may happen. So in order to prevent such things, we have to teach them. That is one. And another thing is, Vamana is a great rhetorician who comes after Dandin. He had written one Kavyalankara Sutrani. And he himself has written a detailed vritti for it. Kavyalankara Sutra Vritti. In fact, he had devoted more space for dosha prakarana. He has given so much of dosha, pada dosha, padartha dosha, vakya dosha, vakyartha dosha. And one such dosha is alankara dosha. In alankara dosha, one dosha is vibhaga upamya. Vibhaga upamya. If one similarity or simile, upamalankara is given, you are not supposed to take the entire thing. You are supposed to take only one part of it. If you are going to take the entire part of upamana, then what will happen? The process for which you have compared will be lost. அதப்போல தமிழில் சொல்கிறேன், இப்போ பசங்களுக்கு நல்லா புரியணும். சார் ஒன்றுத்த கோட் பண்ணார் குமார சம்பவத்தில், தவ பிரசாதாத் குசுமாயுதோபி சகாயமேகம் மதுமேவ லப்த்வா குர்யாம் ஹரஸ்யாபி பினாகபாணேஹே தைரியச்சுதிம் கே மம தன்வினோன்யே. அதுக்கு என்னன்னா, அதில் அந்த மதுமேவ லப்த்வா, அது அஃப்கோர்ஸ் அது பெரிய இன்டர்பிரிட்டேஷன்லாம் இருக்குது, அது வேண்டாம். அந்த மாதிரி நம்ம சுந்தரமூர்த்தி சாருக்கு அபிராம சுந்தரம் சகாயமாக இருந்தார்னு அவர் மதுவோடு என்னை கம்பேர் பண்ணது ரொம்ப சந்தோஷம். அதில் ஒன்றும் வித்தியாசங்கள் இல்லை. ஆனால் அவருடைய சகாயம் மன்மதனுடைய தகனத்துக்கு காரணமாயிடுது. அந்த மாதிரி என்னுடைய சகாயம் இருக்கக்கூடாது. ஆகவே வாமனன் சொன்னதான விபாக உபம்பியத்தை நாம் எடுத்துக்கணுமே தவிர அந்த ஔபம்பியத்தை முழுசாக எடுத்துக்கப்படாது அப்படிங்கிறத உங்களுக்கெல்லாம் தெரிவிச்சுட்டு, ரொம்ப அற்புதமான ஒரு வேலிடிக்டரி அட்ரஸ் கொடுத்த பிரின்சிபல் அவர்களுக்கு நன்றி தெரிவித்து அமைகிறேன். நன்றி, நமஸ்காரம், வணக்கம். क्षम्यतां, मया कश्चन विषयः त्यक्तः. तत्र इतरशास्त्राणां सिद्धान्तशैवस्य च मध्ये अयं किं भेदः अथवा वैशिष्ट्यं किञ्चित् विद्यते. तत्र दार्शनिकविषयाः अन्यत्र सन्ति,
संप्रदाये दार्शनिकविषयाणां प्रभावः प्रायः न दृश्यते। उदाहरणार्थम् अहम् उदाहरणार्थमेव वदामि, अन्यत् तावत् दोषारोपणार्थं न वदामि। यथा वा उपमास्वीकारवेलायां चन्द्र इव मुखम् इत्युक्ते अमावास्यायां सः अदृष्टः भवति वा इति न प्रष्टव्यं किल, मुखम् अदृष्टं भवति वा, तथा एकस्मिन्नेव अंशे मया सादृश्यं स्वीकृतं। तत्र अद्वैतसम्प्रदाये यदि वयं पश्यामः, अद्वैतसम्प्रदाये ये सन्ति ते पूजादिकं कुर्वन्ति। तत्र पञ्चायतनपूजां कुर्वन्ति गृहे, आवाहनं, स्थापनम्, आसनसमर्पणं, पाद्यसमर्पणम् इति एतत् सर्वं विद्यते। परन्तु एतेषां सर्वेषाम् अद्वैतसिद्धान्तस्य च मध्ये सम्बन्धः अस्ति वा? अद्वैतसिद्धान्तः एतेषु पूजादिषु तत्र तस्य प्रभावः अस्ति वा? न। अन्ते वयं किं कुर्मः, सर्वं कृत्वा ब्रह्मार्पणमस्तु, यद्यत् कृतं तत्सर्वं तावत् ब्रह्मार्पणमस्तु इति तथा अन्ते वदामः। परन्तु शैवसिद्धान्ते इदं वैशिष्ट्यं विद्यते, तत्र दार्शनिकविषयाः ये सन्ति, शैवसिद्धान्ते दर्शनविषयाः ये सन्ति ते सर्वेपि दार्शनिकविषयाः पूजायामपि तेषां विषयाणां प्रभावः भवति। इत्युक्ते सर्वे पूजांशाः सर्वेपि दार्शनिकविषयाणां प्रतीकभूताः भवेयुः। कथम् इत्युक्ते तत्र तं विषयं स्वीकृत्य मेटाफिसिकल आस्पेक्ट्स् ऑफ उत्सवास् इन टेम्पल्स् as described in the Shivagamas iti सम्यक् तया स्वीकृतं। साक्षात् मया न श्रुतं, परन्तु विषयम् अहं जानामि। एकं विषयम् अहम् उत्सवसमये एते इदानीं ध्वजारोहणं कुर्वन्ति। ध्वजारोहणम् इत्युक्ते सर्वेपि किं चिन्तयेयुः, तत्र आरम्भस्य तावत् किञ्चित् प्रतीकम् एकं लक्षणं विद्यते, उत्सवः आरब्धः इति। तत् द्योतनाय उपरि ध्वजः तावत् अस्माभिः आरोह्यते। एवमेव शिवस्य वाहनं वृषभः इति कारणात् वृषभध्वजः, वैष्णवालये तत्र गरुडध्वजः इति सामान्यभूतः विषयः इति वयं चिन्तयामः। तथा नास्ति, तत्र एकं तात्विकविषयः अस्ति, दार्शनिकविषयः अस्ति इति शैवागमग्रन्थाः प्रतिपादयन्ति। तादृशविषयाः तया इत्युक्ते दीपादुरैस्वामी महाभागया ते विषयाः प्रतिपादिताः। एकमहं वदामि, किम् इत्युक्ते एते किं वदन्ति, पतिः स्तम्भ इति प्रोक्तः। तत्र स्तम्भः विद्यते किल, सः स्थाणुरिव इति वदामः किल, स्थाणुसदृशः इति विद्यते इति कृत्वा अयं स्थाणुः ध्वजस्तम्भः पतिः विद्यते, पतिसदृशः पतिः एव। तत्र कः पूज्यते इत्युक्ते सदा महासदाशिवः पूज्यते। तत्र पूजायां महासदाशिवाय नमः इति ध्वजस्तम्भे पूजः। ध्वजपटं विद्यते किल, तत्र तावत् वृषभः अस्ति। तत्र तस्मिन् ग्रामे विद्यमानानां सर्वेषामपि जीवानाम् आवाहनं तत्र क्रियते, भावनया आवाहनं क्रियते। यदा ध्वजारोहणं क्रियते तर्हि ग्रामे विद्यमाने सर्वे अपि जीवाः तत्र वृषभरूपेण बद्धाः सन्ति। 10 दिनानि यावत् ते सर्वेपि बद्धाः सन्ति। अत एव एकः सम्प्रदायः अस्ति, ध्वजारोहणमध्ये तु अन्यदेशप्रवर्तकः अवरोहदिने तत्र पुनरागमनं चरेति इति विद्यते। एवञ्च केवलं ध्वजारोहणम् इत्युक्ते सामान्य अनर्थकसंस्कारः न, दार्शनिकविषयाणां प्रभावः तत्र भवति। तत्र वृषभे सर्वे जीवाः अपि भावनया आवाहिताः। 10 दिनानि यावत् उपरि महासदाशिवेन साकं शिवानन्दम् अनुभवन्ति ते। 10 दिनानि उत्सवदर्शनार्थं न केवलम् अस्माकं बाह्य आनन्दः अपि तु अन्यः अलौकिकः अपि आनन्दः तत्र भवति इति कृत्वा एव शिवानन्दं सः अनुभवति। तदर्थमेव 10 कार्याणि इति सन्ति। एकैकस्मिन् दिने प्रथमदिनं तावत् सृष्टिप्रतीकं अदान सोन्निङ्ग अदान सोल्लुंदु अना प्रथमदिने मम अध्यापकैः मम आचार्यैः सभारत्नशिवाचार्यैः महान् कश्चन ग्रन्थः द्रविडभाषया लिखितः, स एव सर्वस्यापि आधारभूतः। ततोपि याழ்पाणं मध्ये केनचित् विद्वद्भ्यां द्वाभ्यां लिखितं विद्यते। अतः आगमेषु विद्यमानविषयाः एव। प्रथमदिनं तावत् सृष्टिप्रतीकं,
द्वितीयं तावत् ईश्वरस्य स्थितिकृत्यप्रतीकम् इति एवं विद्यते। तत्र वृषभस्य उपरि देवः आरोहति किल, तत्र वृषभः तावत् जीवस्य, वृषभः तावत् सर्वेषामपि जीवानां प्रतीकभूतः। प्रतिदिनम् आलयं मन्दिरमस्ति। अस्माकं द्रविडदेशे यदि पश्यामः, गर्भगृहे शिवलिङ्गं विद्यते, तत्र परशिवः विद्यते। पुरस्तात् सुदूरं तावत् एकः नन्दी विद्यते, वृषभः विद्यते। नन्दी, नन्दः अस्य अस्ति, नन्दी नन्दः, आनन्दः, शिवानन्दः तस्य अस्ति। कीदृशशिवानन्दः इत्युक्ते प्रतिदिनं शिवं पश्यन् अस्ति सः, शिवदर्शनानन्दः अस्ति, प्रतिदिनं शिवदर्शनानन्दः अस्ति। तत्रापि त्रयः पादाः भवेयुः, पादत्रयं तावत् बहिः भवेत्, एकः पादः तावत् अन्तः स्थापितः स्यात्। किमर्थं पादधर्मः, ज्ञानं, वैराग्यम्, ऐश्वर्यम् इति। ऐश्वर्यपादं तावत् देवस्य पुरतः, तत्र पादत्रयं तावत् अन्तः स्यात्, एकः पादः तावत् पुरतः निक्षिप्तः स्यात्, वैराग्यपादः पुरतः निक्षिप्तः स्यात् इति। तदर्थं प्रतिदिनं यदि एवं पश्यति जीवः, एकस्मिन् दिने शिवः गर्भगृहात् बहिरागत्य अस्य उपरि आरोहणं करोति, तदेव वृषभवाहनत्वेन। तत्र वृषस्थं शङ्करं दृष्ट्वा पुनर्जन्म न विद्यते। किं कारणम् इत्युक्ते अस्य जीवस्य उपरि तावत् ईश्वरः स्वयमागत्य आरोहितवान् इति कृत्वा पुनः जन्म नास्ति इति एतादृशविषयाः। तदनन्तरम् अन्तिमदिने तीर्थवारी इति, तत्र तीर्थशब्दस्यापि जलमित्येव अर्थः, वारिशब्दस्यापि जलमित्येव अर्थः। तथा न, तत्र तीर्थशब्दस्य पुण्यमित्यर्थः, पुण्यवारी। तस्मिन् दिने तस्मिन् देवालये यः तडागः विद्यते, तत्र शिवगङ्गायाः आवाहनं, सर्वासामपि नदीनाम् आवाहनं। हे देवी गङ्गे यमुने नर्मदे च सरस्वती सिन्धो कावेर्यत्र जलाशये सन्निधि भव सर्वस्य तीर्थार्थम् इदम् उत्तमम् इति प्रार्थनां कृत्वा सर्वासामपि नदीनां तत्र आवाहनं। तत्र अर्चकः अस्त्रदेवेन साकं तत्र किं निमज्य उपरि आगच्छति, तेन शिवानन्दस्य अनुभवः भवति। तत् दीक्षासदृशः आचार्याभिषेकः इति एकं कर्म विद्यते, संस्कारः। तत्र घटैः अभिषेकः क्रियते, तत्सदृशः। एवं दृष्ट्या तत्र उत्सवानां तात्विकविषयाः प्रतिपादनीयाः। तदानीमेव तत्र अस्माकम् एवं क्रियाद्वारा दर्शनविषये यथा वा प्रवेशः स्यात्, तथा शैवागमानाम् उद्देश्यं विद्यते। पाद्यं किमर्थं दीयते, स्नानं स्वात्ममलापहं। यदा वा अर्चकः स्नानं करोति, तत्र शिवस्य मलम् अन्यत्र अपगच्छेत् इति तादृशबुद्ध्या न, मम मनसि विद्यमानं मलं मनसः अपगच्छेत्। स्नानं स्वात्ममलापहं, शुभमयैः गन्धैः समालेपनं, सद्वस्त्राभरणं सुगन्धिकुसुमैः मालाभिरभ्यर्चनं, सालङ्कार सदाशिवस्य विधिवत् धूपप्रदानम् अणोः जीवस्य ज्ञानार्थम् इति वदति। ते सर्वेपि विषयाः दीपा दुरैस्वामी महोदयया प्रतिपादिताः इति तस्याः कृते अपि अभिनन्दनानि समर्पयामि।